कॉलेज अभिमत विद्यापीठम सादरं प्रस्तौति मिथोपचरणं अनुक्षन्तव्यम् मूललेखनं प्रभावर्धन दिलीप महोदयः अनुवादः डॉक्टर कुलकर्णी कीर्तिः दिग्दर्शनं केतकी अमोघ मिश्र सादरं प्रस्तूयते मिथोपचरणं अनुक्षन्तव्यम् तत्र न्यूयार्के अतिशीतं वर्तते। शीतं तत्र वर्तते न्यूयार्के, तर्हि अत्र कस्मात् शीतकः? वत्स सुरेन्द्र, कथमसि? सर्वं कुशलं खलु? आम् एवं किल? प्रणिधाय वक्तव्यं रे। सुरेन्द्र, कथमस्ति तत्र? किम् अस्माभिः तत्र आगन्तव्यं? किमर्थं? किन्तु कथं शक्यम्? अरे शृणु, माने गृहाणि त्वया सह वक्तुमिच्छति। किं रे वत्सः? ओमो एवमेव किल? किं वक्ति सा? ओहो, अग्रिममासे विवाहस्य षष्ठम्यपूर्तिर्भविष्यति नु। कस्य? कस्य विवाहस्य? अस्य किम्? आवयोर्विवाहस्य। तत्र अमेरिकादेशे भव्य समारोहरूपेण आयोजयति सः। यच्च सुरेन्द्र, किमेतत् समायोजनम्? केवलं तदर्थम् अमेरिकादेशम् आगन्तव्यं किम्? तेभ्यो अमेरिकावासिभ्यो आश्चर्यमस्तु। विवाहस्य षष्ठ्यब्दपूर्तेः अत्र भारतीयेभ्यो न किमपि आश्चर्यं। न ओ वीरमदानुना अन्तर्राष्ट्रीयः दूरभाषाः खलु मह्यं यच्छतु। वत्स, स्थगयामि इदानीम्। पुनर्वदामः। स्वेदकं निष्कासयामि किम्? न्यूयार्कं प्रति दूरभाषा समाप्तो नु? निष्कास्यता। युष्माकं व्यवस्थासचिन्तया वदाम्यहम्। अन्यथा मम किं तेन स्वेदकेन? ज्ञानार्थं सुरेन्द्रः कदा दूरभाषां करिष्यति पुनः? सायङ्काले करिष्यामि इति उक्तं तेन। सायङ्काले करिष्यति। माने, अद्य यावत् मया कानिचित् कर्माणि त्वत्तः निलीनानि। तुभ्यम् अकथयित्वा मम आत्मा न शान्तिं प्राप्स्यति। नमः शिवाय। नमः शिवाय। सुरेन्द्रस्य दूरभाषात् प्राक् मया सर्वं कथनीयमेव तुभ्यं। नमः शिवाय। नमः शिवाय। शृणु, स्मरसि त्वं? नमः शिवाय। श्वशुरमहोदयः तव तातः मरणासन्नः आसीत्।
त्वमेव तमसि जातो स्पष्ट भवेत् न सदीपा अंतर्गृहे देवालयस्य दीपं प्रज्वालय परंतु कथं भविष्यति चिंता मास्तु अहमस्मि माता वदातु भविष्यति सर्वं यथा योग्यम् रामदा प्रणितेन मधुना श्वश्रु महोदयान् प्रणीत तस्याः किं प्रणितेनं स्वयं सिद्धा एव सा अहं अनर्षे वदामि तामपि प्रणीतः रात्रौ किं माता रात्रौ विलम्बेन न आगन्तव्यम् आम् अन्यच्च प्रतिशृणोतु मे शब्दम् वदतु अन्तिमं शब्दं वदतु अधुना यूतक्रीडायां धनव्ययं न करिष्यामि इति पश्यतु कुत्र वर्णातत्त्वमनुष्याय प्रतिशृणोति भवान् आं जानामि भवान् प्रियमाणः अहं प्रतिशृणोमि तं शब्दं परिपाल्यताम् श्वः प्रभृति केवलं भवान् वदतु श्वः प्रभृति कस्यामपि द्यूतक्रीडायां धनं न पश्यामि न पठिष्यामि सम्पूर्णं वाक्यं कस्यामपि द्यूतक्रीडायां धनं न पठिष्यामि एकम् अवशिष्टं तदपतयित्वा प्राणत्यागो न शक्यः एकं नियोगकर्म अस्ति भवत्कृते मम उपधानस्य अधः स्यूतो वर्तते तमपगच्छतु सहस्राणि रूप्यकाणि सन्ति गणयामि किं गणितानि एव मम मित्रमस्ति गणमहोदय नाम जीवसखा मम मया ऋणरूपेण दत्तं तस्मात् गणपितृव्यं प्रति दातव्यं दास्यामि निवासस्थानं तत्र एव जनता विद्यालयस्य पुरतः जनता विद्यालयस्य नाम भवनं तस्य कैलासभवनं मम अन्तिमेच्छा अद्यैव दातव्यम् दास्यामि सुखेन अधुना न पतिष्यामि आमन्त्रे तद्दिने एव अन्त्यसंस्कार पश्चात् अहं रूप्यकाणि गृहीत्वा गणमहोदयस्य निवासं गतः। तत्र गत्वा पृष्टं तर्हि किं दिनपूर्वमेव सोऽपि सत्यतया कैलासं गतः।
एकस्मिन् नवीनं किं कथितमिष्मभिः ज्ञातपूर्वं खलु एतत् परन्तु एतावत्पर्यन्तमेव जानासि इदानीम् अग्रे शृणु यत् न ज्ञातपूर्वं मत्समीपे 10,000 आसीत् गणामहोदयस्तु कैलासवासिनः तदा तानि रूप्यकाणि मयैव उपयुज्यन्त उपयुज्यन्त किमर्थम् किम् अश्वद्धिति ततः ततो वेदितं सर्वं न परं युष्माभिस्तु तातमहोदयाय प्रतिश्रुतमासीत् कस्यामपि कौलिने धनं न पणिष्यामि इति श्वः इति प्रतिश्रुतं मया तु प्रतिदिनेव पठितम् रिक्तमिव भाति माम् रिक्तम् एव भायात् द्रव्यभारो निर्गतो नु न तदानीम् अद्य इदानीं रिक्तं भाति तुभ्यं सर्वं कथयित्वा मनोभारः निर्गतः मम मारे स्वागम् औषधस्य समयः जातः आनयामि का एषा नूतना गुलिका चिन्तानाशस्य कृते मस्तिष्कं शान्तं वर्तेते इत्यर्थः त्वयापि गृहीतव्या एका मया किमर्थम् आवश्यकता भवेत् यतः इतोपि एका स्वीकृतिः अवशिष्टा कस्य विषये श्वश्रू महोदयायाः तव अम्बायाः अम्बायाः किम् श्वश्रू महोदयस्य निवर्तनपश्चात् तव अम्बा अस्मद्गृहम् आगच्छति दिवसार्थं प्रथमवारम् उपनिवासः दिनद्वयान्तरे एव रात्रौ आक्रन्दन्ति जागृता अपरदिने सा यत् गता सा गता एव न कदापि पुनः आगता तदेव वक्तुमिच्छामि तव अम्बायाः अत्र निवासः मह्यं न जुष्टः सर्वदा एव मां निरीक्षमाणा सा सततं माम् उपदिशति स्म क्षणं यस्य कस्यापि सूचनं तर्जनं प्रच्छनं वा तेन अहम् अस्वस्थो जातः मया यत् किमपि अपचरितं तस्य एतदेव कारणम् किं कृतं युष्माभिः तस्यां रात्रौ भोजनपश्चात् पाकगृहे तव प्रक्षालनमार्जनकर्म प्रचलितमासीत् जामातः अहो जामातः अत्र आगन्तव्यं पाकगृहे तव किं प्रयोजनम् उपविश किमुक्तं मया यदि अस्माकं कोक्कणप्रान्ते जनिम् अलक्ष्यत तर्हि विश्वसिति भवान् भूतपिशाचानि सन्ति इति शी किं लिहति भवान् गोलिका विमलेका गोलिका निष्ठिवत् प्रथमं तावत् बालैव गोलिकां किं लिहति तर्हि शृणु एकदा अस्माकं ग्रामस्य समीपे एकं जीर्णगृहमासीत् तत्र एकदा रक्तललाटं बिभ्रति मुक्तकेशी विकटं हसन्ति भवत्याः सदृशी एका पिशाची दृष्टा कैश्चिज्जनैः न एवं केवलं तस्याः पादौ बकस्यैव आस्ताम् एतत् सर्वं दृष्ट्वा ते जनाः एवं भयभीताः यत् ते ज्वरान्विता एव जाताः भवत्याः परिणामः जातः मम हस्तपादम् अपिन्वत् पश्यतु नाम एतत् दिनत्वं भूतभयकारणात् किल अहं मन्ये वातेन स्यात् अत्र आगच्छत न उपविश एतत् ककुत्वत् उपवेशनं शोभते किं सरलम् उपविशतु यत्र असयति एषा पिशाची सा पिशाची यदपि शृणु
एकदा ग्रामकूपस्य समीपे अमावास्यायां रात्रौ तिस्रः स्त्रियः केशप्रसादयन्त्यः उपविशन्। केशप्रसादने क विशेषः? केशप्रसादने न विशेषः, किन्तु ताः मस्तिष्कं स्वशरीरात् उत्पाट्य वामहस्ते गृहीत्वा केशप्रसादनं कुर्वन्ति स्म। अधुना वदतु। किं वदामि भयावहम्। श्वश्रुमहोदय अपि जानाति किम्? अस्माकं मुम्बै नगरे राक्षसाः सन्ति इति। न कदापि श्रुतम्। आगच्छतु आगच्छतु तत्र आगच्छतु। तत्र पुराताष्टागारनिकटे एकं पत्रप्रेषणस्थलमस्ति। तस्य अधिष्ठाता दिवटे महोदयः सायंकाले कार्यस्थले एव दिवं गतः। पूर्णरात्रं सभृतावस्थायामेव अतिष्ठत्। एवं श्रुतं यत् अद्यापि तस्य आत्मा पत्रागारस्य आवारे परिभ्रमणस्ति। कोऽपि सायंकाले पत्रं प्रेषयितुं पत्रपेटिकां गच्छति तर्हि पेटिकायाः एको हस्तः बहिरागच्छति। पेटिकायाः एको हस्तः बहिरागच्छति। तस्य कण्ठं च बान्धवानां श्मशानस्थानं वर्तते, परन्तु अधुना न किमपि कारणं चिन्तायाः। जनप्रवादः आसीत् यत् श्मशानात् अतृप्ता आत्मानः बहिरागच्छन्ति, इतस्ततः भ्रमन्ति स्म। केचित् जनाः तान् पश्यन्नपि। अहं न जानामि किं सत्यं किम् असत्यं। अपि अहम् एकाकिनी एव अत्र शैष्ये। विदतु न कोऽपि अत्र आगच्छेत्। न पिशाची न धूर्तात्मा सर्वजनः। एकमेव अवशिष्टम्। शुभरात्रि। मया लिङ्गनूतनमहोदयेन सार्धं पूर्वमेव एका योजना कृता।
वृद्धेभ्यः वर्तते तस्य माता मापि भवती गन्तुमिच्छति नु अहं स्वयं भवतीं यानस्थानकं प्रापयिष्यामि चिन्ता मास्तु मा बिभेदु अद्य कथितं मया जानाम्यहम् एतत् सर्वम् अतिविस्मयकारकं तथा च क्लेशकारकं वर्तते किन्तु वस्तुतः कथितं सर्वमधुना सर्वं न कथितम् एकम् अवशिष्टम् इतोपि अवशिष्टं जलं पिबत अतिवक्तव्यात् कण्ठशोषः स्यात् शृणु आवयोर्विवाहस्य वर्धनदिने प्रतिवर्षम् अस्मत् कार्यक्रमः सन्ति आवयोरुपक्रमः न कदापि खण्डितः परं केवलम् एकवारं विवाहस्य पञ्चमवर्धनदिने त्वम् अविद्यमानमर्चविदे अम्बायाः स्वास्थ्यकारणात् सुरेन्द्रेण सह तत्र गतवती अहं द्विघ्राणि दिनानि स्मराम्यहम् अहम् एकाकी एव गृहे आसम् सायंकाले अकस्मात् मम महाविद्यालयिना सखी अस्मद्गृहम् आगता मां मेलितुं का सखी शकुन्तला इति आवयोर्विवाहसमारोहे आगता सा अपि च यस्या नाममात्रम् आवयोर्वादनिमित्तमासीत् सा शकुन्तला सा शकुन्तला अत्र आगता अस्मद्गृहम् आगता सायंकाले परं चिरकालं स्थिता सा वर्षम् अमेरिकादेशे आसीत् सा विवाहबन्धं कृत्वा तत्र भारतम् आगता वार्तालापे नैके विषयाः उदीरिताः गतस्मृतयः परस्परेषाम् अनुभवः वैवाहिकं तस्याः दुःखानि तदुपरि मम अनुसान्त्वनम् एवमेव रात्रेः एकादशवादनं जातमधुना माधव त्वयि भृशं परिवर्तनं जातम् परिवर्तनं नाम कथं महाविद्यालये तु कियत् गर्जसि स्म गर्जनासु कथम् अपि विस्मृतं सर्वम् आङ्ग्लशासनम् उत्थापयितुं क्रान्तिकारकसमूहं प्रविशामि उष्णगोलकान् अनुप्राप्स्यामि शस्त्रस्य शिक्षणं प्राप्स्यामि एवमेव परन्तु अम्बादानुवमन्यत तदेव अन्ततो गत्वा साध्यं क्रियते तर्हि सर्वसामान्यः मध्यमवर्गीयः प्रापञ्चकः नाम सत्यं माधव अपि त्वं सुखी किल सुखी अस्मि इति वक्तुं न कापि आशङ्का अपि प्रज्ञां क्रीडसि अन्तःकरणेन स्निह्यामि न वा इति न जानामि परन्तु अधुना परस्पर सहवासः चिरपरिचितः द्वयोर्मदस्य किं कारणं न किमपि विशिष्टम् अहमेतादृशी रूपवती आम् विदुषी आम् कर्तृत्ववती सर्वेषाम् अहं स्तुतिभाजनम् किन्तु एतेन न कदापि स्तुतिपरः शब्दः उच्चारितः न एकवारं शकुन्तले मारुति धीरा भव अपि पृच्छामि किमपि
माला गच्छति माला गच्छति रे माला गच्छति यदि सापत्ते त्वमत्र साक्षात् तरी सर्वं प्राप्तं भवेत् सर्वम् अहं त्वं मम वैवाहिक जीवनं पलायनं न शक्यं स सोपानमार्गेण आगच्छति निलय निलय अत्र निलय अत्र निलय संवत्सरे वर्धनदिनः एकवारम् अस्ति नु पञ्चवर्षाणि अधिकानि कस्य किम् आवयोर्विवाहस्य पंचवर्षाणि अतिशीघ्रम् अतीतानि विस्मरतु शीघ्रं स्वभावः आम् वस्त्रासनं कृत्वा आगच्छामः अनभिज्ञा आसीत् आवां शयनकक्षे निद्रिष्टौ परं तस्मिन्नेव कक्षे वस्त्रपीठके शकुन्तला आसीत् पूर्णरात्रं माधव वासिता खलु जलं दे No. जलं यच्छामि पिबामि
इच्छितानि अतिबुद्ध एव त्वं तावती रात्रौ एकाकिनीं कथं गच्छामि आप्रभातं प्रतीक्षितामि याप्रमाणं वस्त्रपीठके निले प्रभाते यथा त्वं प्रसादनार्थं गता तावती कार्यपलायितासा तव प्रज्ञानात् पूर्वम् अद्य यावत् त्वम् अनभिज्ञानिकस्य मम कथनं समाप्तम् इदानीं सर्वम् इतः परं नाहं स्वयम् अपराधी इति भावयामि मागे तुही वृषकन्यायं कृतवान् अङ्गीकरोमि तव तातान् वञ्चितवान् मातरं निष्कासितवान् अपि च विवाहस्य वर्धनदिने आवयोः शयनकक्षे सखीं विलीनवान् अवश्यो न क्षमः किन्तु मया सर्वं कथितमित्थं बोधं तुभ्यं माने मया चिन्तितं त्वं प्रोत्सिसि मह्यं किन्तु त्वं तु चित्तप्रज्ञा इव समाप्तं तव कथनम् आत्मनिवेदनम् इदानीम् अहं वक्तुकामास्मि शृणु तथावत् आवयोर्विवाहकार्ये युष्माकं पितृष्वसा अग्रेसरा युष्मत्कृते कन्यावर्णात् प्रभृति सर्वमेव तया निश्चितम् आम् इतरौ तु बाल्ये एव पञ्चत्वं गतौ तत्स्थाने पितृशसा एव मत्कृते सर्वस्वं सा यत् चिन्तयेत् यां कन्यां मत्पत्नीरूपेण वृणीयात् तयैव सह पतिधर्मं पालयिष्यामि इति मे सुनिश्चितम् तथा विवाहसमये अन्तःकलहस्य निवारणात् पर्यन्तं मया पुत्रदृष्टात्वं तदेव कथयामि स्मरतयुयाम् किम् मुहूर्तसमये यथा अन्तःपटः दूरीभूतः युष्माकं कण्ठे मया वरमाला अर्पिता तस्मिन्नेव समये युष्माकं पितृष्वसा भूतलं पतिता स्मरामि किञ्चित्
किं भवान् जानाति तस्य कारणम्? शिरवेणवा अम्लपित्तेन स्यात्। न सत्यं कारणम् इदमासीत् यत् युष्माकं पितृश्वसा बलपतिता युष्माकं पितृश्वसा निश्चितवधूः न अहम् अन्या एव। किं वार्तकवधूः न त्वं? तर्हि सा अन्या का? मम मातुलकन्या वत्सला सा गौरवर्णा कुमुदीया सुस्वरूपा आसीत्। किन्तु मम विवाहस्तु न कुत्रापि युज्यते स्म। मम रूपं कुण्डल्या मङ्गलग्रहस्य लौकिकार्थेन विवाहार्थं सर्वम् अयोग्यम्। युष्माकं पितृश्वसा विवाहविधिम् अनुसरन्ती कुलख्यातिं प्रतिष्ठां रक्षन्ती आसीत्। विचारेण अत मम पितृभ्या एषा योजना कल्पिता। एकवारं सम्पन्नमात्रे विवाहे न किमपि ब्रूयात् तथैव अभूत्। हे भगवान्, नाम यूयम् अस्मान् वञ्चितवन्तः। प्रायः एका कन्या दर्शिता अपरया सह विवाहः करणीयः। कीदृशमपचरणं घोरकपटं। तत्र अमेरिकादेशे समारोहः क्रियते षष्ठव्यपूर्तेः समारोहार्थं। तस्य मूलाधारः एव प्रश्नः। शाठ्यं सर्वं। भोः पश्यतः एतावान् सन्त्रासः न योग्यः। ब्रह्मदेवः स्वये एव विवाहबन्धनं निश्चिनोति। 60 वर्षाणि प्रपञ्चस्य कृतः अवभ्या कृतं नु काष्ठं काष्ठं विचित्र्य एतत् हिरं रचितं। सर्वाणि सुखदुःखानि द्रव्यसञ्चयः अपत्ययोः भरणपोषणं तयोर्शिक्षणं सर्वमेव एकजीवतया कृतम्। आवयोः प्रपञ्चस्य मूलाधारः स्नेहेन विभक्तः। अत एव एतावन्ति 60 वर्षाणि सुखेनैव अधिकारी। किं वदाम्यहं सत्यं नु? सुरेन्द्र, आगमिष्यावः तत्र अमेरिकादेशम्। आमां षष्ठ्यपूर्तेः समारोहार्थम्। आमाम्। किमर्थमेव हसितं? किमपि सः न किमपि। सुमे सुरेन्द्रेण निश्चितं यत् अमेरिकादेशे समारोहः भविष्यति। तत्पश्चात् आवाभ्यां सुनीं प्रति केनडादेशं गन्तव्यम्। केनडादेशं? किमर्थं? मधुचन्द्रार्थम्। पत्योर्गुणागुणम् अन्वाबद्धं परस्परं वैवाहे प्रीतिबन्धोऽयं वृद्धिं प्राप्नोतु प्रत्यहम्।